वाजस्य मा वाजस्य मा प्रसवेन मा वाजस्य मा प्रसवेन मा प्रसवेनोद्ग्राभेण प्रसवेन मा प्रसवेनोद्ग्राभेण प्रसवेनोद्ग्राभेणोद्ग्राभेण प्रसवेनोद्ग्राभेणोत् प्रसवेनेति प्रसवेन उद्ग्राभेणोद्ग्राभेणोद्ग्राभेणोद्ग्राभेणोद्ग्राभेणोद्ग्राभेणोद्ग्रभीत् उद्ग्राभेणेति उद्ग्राभेण उद्ग्रभेदग्रभेदुदग्रभेत् अचा सपत्नागुम् अचाचा सपत्नागुम् इन्द्र सपत्नागुम् अचाचा सपत्नागुम् इन्द्रः सपत्नागुम् इन्द्र सपत्नागुम् इन्द्रो मे महेन्द्र सपत्नागुम् इन्द्रो मे निग्राभेण महेन्द्र मे निग्राभेण मे निग्राभेणाधरागुम् अधरान् निग्राभेण मे निग्राभेणाधरान् निग्राभेणाधरागुम् अधरान् निग्राभेणाधरागुम् अकरकरधरान् निग्राभेणाधरागुम् अकः निग्राभेणेति निग्राभेण अधरागुम् अकरकरधरागुम् अधरागुम् अकः अकरित्यकः उद्ग्राभञ्च चोद्ग्राभमुद्ग्राभञ्च निग्राभञ्चोद्ग्राभमुद्ग्राभञ्च निग्राभम् उद्ग्राभमित्युते ग्राभं च निग्राभञ्च ब्रह्म च निग्राभञ्च ब्रह्म निग्राभमिति निग्राभं च ब्रह्म च देवा च ब्रह्मदेवाः ब्रह्मदेवा अविवृधन् देवा ब्रह्मदेवा अविवृधन् देवा अविवृधन्नित्यविवृधन् अचा सपत्नान् अचाचा सपत्नान् इंद्राग्नि सपत्नान् अचाचा सपत्नान् इंद्राग्नि सपत्नान् इंद्राग्नि मे इंद्राग्नि सपत्नान् इंद्राग्नि मे इंद्राग्नि मे विशोचीनान् मे इंद्राग्नि मे विशोचीनान् मे विशोचीनान् मे विशोचीनान् मे विशोचीनान् व्यस्यताम् विव्यस्यताम् अस्यतामित्यस्यताम् वसुभ्यस्त्वा रुद्रेभ्यः वसुभ्यगिति वसुभ्यः रुद्रेभ्यस्त्वा आदित्येभ्यस्त्वा त्वाक्तवत्तं त्वाक्तकुं रिहाना अक्तं त्वाक्तकुं रिहानाः अक्तकुं रिहाना अक्तमक्तकुं रिहाना विगिन्तु रिहाना अक्तमक्तकुं रिहाना विगिन्तु रिहाना विगिन्तु वयो विगिन्तु रिहाना विगिन्तु वयः विगिन्तु वयो विगिन्तु वयः वयः